अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। अद्य पश्चिमबंगाल बिहार राज्ययोः प्रधानमन्त्रिणः नरेन्द्रमोदिनः निर्वाचनप्रचारः। पश्चिमबंगालराज्यस्य बैरकपुर, हुगली, आरामबाग, हावड़ा इत्येतेषु स्थलेषु प्रचारानन्तरं सायं प्रधानमन्त्री पटनानगरे कुर्यात् मार्गीयं प्रचारम्। रायबरेलीति स्थले तावत् अमितशाह, अमेठीति स्थले योगी आदित्यनाथः कुर्यातां कांग्रेसदलस्य विरोधे प्रचारम्। तत्रैव इंडी इति संयुतिप्रत्याशी समर्थने अखिलेश यादवस्य बाराबंकी स्थले भवेत् जनसभायोजनम्। राहुल गांधी तावत् दिल्ल्यां कुर्यात् युवभिः समं संवादम्। उद्घाटितं तावत् बद्रीनाथ धाम्नः अपि द्वारं। 15 क्विंटल भारमितैः पुष्पैः सज्जितः मन्दिरपरिसरः। श्रद्धालूनां सौविध्यार्थं प्रशासनं समेत्य मन्दिरसमित्या कृताः विशेषप्रबन्धाः। मध्यप्रदेश, छत्तीसगढ़, विदर्भ, मराठवाड़ोत्तराखंड समेतेषु अनेकेषु क्षेत्रेषु अद्य झञ्झावातेन समं जलीयोपलवृष्टेः संभावना। 40तः 50 किलोमीटर परिमित प्रतिहोरागत्या झञ्झावातस्य ख्यापिता अस्ति तत्र तत्र सञ्चेतना। अथ क्रीडावार्तासु मुम्बईदल विरुद्धं जयेन समं कोलकाता इति दलेन सुनिश्चितम् अन्तिमचतुष्के स्थानम्। अद्य तावत् प्रथमे द्वन्द्वे चेन्नई राजस्थाने इति दलयोः मध्ये भवेत् स्पर्धा। द्वितीया स्पर्धा तावत् बेंगलुरु दिल्ली दलयोः मध्ये भवेत् क्रीडिता। साम्प्रतं विस्तृतीकृताः वार्ताः। लोकसभा निर्वाचनस्य अवशिष्टेभ्यः चरणेभ्यः सर्वाणि अपि दलानि सवेगं प्रचारे संलग्नानि सन्ति। अत्र क्रमे भाजपेति दलस्य वरिष्ठः प्रचारकः अथ प्रधानमन्त्री नरेन्द्र मोदी अपि अनुक्रमं प्रचारं समाचरति। तावत् प्रधानमन्त्री नरेन्द्र मोदी अद्य पश्चिमबंगाल बिहार राज्ययोः निर्वाचनप्रचारं कुर्यात्। अत्रान्तरे सर्वादौ प्रधानमन्त्री पश्चिमबंगालराज्यस्य बैरकपुर, हुगली, आरामबाग, हावड़ा इत्येतेषु स्थलेषु प्रचारं समाचर्य सायं बिहारराज्यस्य राजधान्याम् एकं मार्गीयं प्रचारमपि कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी ओडिशा राज्यस्य बरगढ़स्थले लोकसभा निर्वाचनपरां विशाल जनसभां सम्बोधितवान्। असौ राज्यस्य नवीन पटनायक नेतृत्वयुते प्रशासने भृशं वाक्प्रहारं कृतवान्। प्रधानमन्त्रिणा तत्र उक्तं यत् अद्य सम्पूर्णे हि राज्ये बीजेडी इत्यस्य दलस्य नेतृवर्गस्य विरुद्धं प्रबलः आक्रोशः अस्ति। तेन विश्वासः प्रकटितः यत् ओडिशा राज्यस्य जनाः विधानसभायां लोकसभायां च भाजपा इत्येतत् दलम् आशीर्वादराशिभिः तस्मिन् क्रमे नूनम् अलङ्करिष्यन्ति इति। राज्यप्रशासनं तर्जयन् प्रधानमन्त्री अवदत् यत् जगन्नाथमन्दिरस्य श्रीरत्नभण्डारस्य गर्भगृहस्य अन्तःकक्षस्य कुञ्जिकाः गत 6 वर्षेभ्यः लोपिताः सन्ति। प्रधानमन्त्री पृष्टवान् यत् बीजेडी इत्येतत् दलीय प्रशासनम् अस्मात् विषयात् पलायनं किमर्थं करोति इति। जगन्नाथ जी मंदिर के श्री रत्न भंडार की चाबियां पिछले 6 साल से गायब है। श्री रत्न भंडार में अकूत धन दौलत है, लेकिन उसकी सही स्थिति सामने नहीं आ रही है। उड़ीसा सरकार श्री रत्न भंडार की जांच रिपोर्ट को सामने नहीं आने दे रही है। आखिर उड़ीसा सरकार किसका हित साध रही है? प्रधानमन्त्री उक्तवान् यत् ओडिशा राज्यस्य पुत्री अद्य देशस्य राष्ट्रपतिपदवीं निभालयन्ती राजते। कांग्रेस दलं परं राष्ट्रपतिपदासीनायाः तस्याः पुत्र्याः अपि अपमानं करोति इति प्रधानमन्त्री आरोपितवान्। लोकसभा निर्वाचनस्य चतुर्थचरणे नवराज्यानां केन्द्रशासितप्रदेशस्य च एकस्य 96 आसनेषु मे मासस्य 13 दिनाङ्के अर्थात् श्वः आयोक्ष्यमाणाय मतदानाय गतदिने प्रचारः
समाप्तिं गतः। अत्रान्तरे सर्वेषामपि दलानां वरिष्ठप्रचारकाः सवेगं प्रचारं कृतवन्तः। एतस्मिन् हि चरणे केन्द्रीयमन्त्रिणः अर्जुन मुण्डा इत्येतस्य, गिरिराजसिंहस्य, जी किशन रेड्डी इत्येतस्य अथ कांग्रेसदलस्य नेतुः अधीर रञ्जन चौधरी इत्येतस्य, सपा प्रमुखस्य अखिलेश यादवस्य अनेकेषाम् अन्येषामपि नेतॄणां राजनीतिकः भाग्यनिर्णयः भविष्यति। वार्ता यदा रायबरेलीति लोकसभासनस्य भवति तदा आसनमेतत् पूर्वतः कांग्रेसदलस्य नियन्त्रणे अस्ति इति सर्वैः ज्ञायते। ऐषमः निर्वाचने रायबरेलीति लोकसभासने विजयं प्राप्तुं भाजपेति दलस्य वरिष्ठः नेता अथ केन्द्रीयगृहमन्त्री अमितशाहः अद्य तत्र प्रतापगढ़ गोण्डास्थलयोः भाजपेति दलस्य प्रत्याशी समर्थने प्रचारं समाचरेत्। हमारे तीनों चरण से सबसे ज्यादा सफलता हमें चौथे चरण से मिलेगी और निश्चित रूप से हम 400 पार। हैदराबाद नगरे वार्ताहर सम्मेलनं सम्बोधयन् केन्द्रीय गृहमन्त्री अमितशाहः प्रत्यपादयत् यत् एतस्मिन् लोकसभा निर्वाचनक्रमे आन्ध्रप्रदेशे तेलंगानाराज्ये च एनडीए भाजपा इत्येताभ्यां पूर्णतः विजयः भवेत् नाम इति। हमारे तीनों चरण से सबसे ज्यादा सफलता हमें चौथे चरण से मिलेगी और निश्चित रूप से हम 400 पार की ओर आगे बढ़ेंगे। चौथे चरण में आंध्र प्रदेश और तेलंगाना का भी मतदान है। मैं आपको विश्वास के साथ कह सकता हूं कि दोनों राज्यों में एनडीए और भारतीय जनता पार्टी कंप्लीट स्वीप करने जा रही है। इंडी इत्येतां विपक्षिदलीय संयुतिं च आलक्ष्य भाजपे इत्येतदलीयः वरिष्ठनेता केन्द्रीय गृहमन्त्री च अमितशाह अत्र स्पष्टं घोषितवान् यत् नरेन्द्र मोदी अनारतं तृतीयवारं नूनं प्रधानमन्त्रिपदं निभालयिष्यति। इस देश की जनता पूर्व हो, पश्चिम हो, उत्तर हो, दक्षिण हो या नॉर्थ ईस्ट हो, हर कोने में मोदी जी के साथ प्रचंड समर्थन के साथ खड़ी है। इंडी अलायंस के जितने भी चट्टे बट्टे हैं वो सभी को मालूम है कि हम 400 पार करने जा रहे हैं। मोदी जी तीसरी बार इस देश का प्रधानमंत्री बनेंगे, इसलिए इस प्रकार की भ्रांति फैला रहे हैं। मैं देश की जनता के सामने स्पष्ट करना चाहता हूं कि भाजपा के संविधान में ऐसा कोई प्रोविजन नहीं है। मोदी जी ही 29 तक नेतृत्व करेंगे और मोदी जी ही आने वाले चुनाव का भी नेतृत्व करेंगे। लोकसभा निर्वाचन प्रचाराय लेहनगरं प्राप्तः भाजपा इत्येतद्दलीयः नेता अथ केन्द्रीय मन्त्री किरेन रिजिजुः अवदत् यत् कांग्रेसदलीय प्रशासनावधौ एतत् सम्पूर्णमेव क्षेत्रं विकासात् वञ्चितः आसीत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे तावत् अत्र बहुवधिक विकासकार्यं जातमस्ति इति। भाजपा इत्येतस्य दलस्य प्रवक्ता सुधांशु त्रिवेदी दिल्ल्याः मुख्यमन्त्रिणम् अरविन्द केजरीवालम् आलक्ष्य उक्तवान् यत् सः कारागारात् बहिः आगत्य भगवतः हनुमतः दर्शनं कृत्वा अपि स्वपक्षतः प्रायोजिते वार्ताहरसम्मेलने एकवारमपि भगवन्तं श्रीरामं न स्मृतवान्, न वा तस्य नाम्नः एव सङ्कीर्तनं विहितवान् इति धिक्। भाजपा इत्येतस्य दलस्य दिल्ली प्रदेशाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ अरविन्द केजरीवालम् उद्दिश्य उक्तवान् यत् केजरीवालः दिल्ली प्रदेशमेव वञ्चितवान् इति। तेन उक्तम् एतदपि यत् असौ चिन्तयेत् जून् मासस्य प्रथमदिनाङ्कात् परं किं भवेत् इति। कांग्रेस दलीयाध्यक्षः मल्लिकार्जुन खड़गे बिहारस्य राजधान्याम् उक्तवान् यत् भाजपा इत्येतद्धि दलं हिन्दु मुस्लिम वर्गीयान् जनान् अनेक विषयेषु विभाज्य कुत्सितां राजनीतिम् अनुसरति, परन्तु वर्गद्वयीयः जनसमूहः अवगतवान् अस्ति यत् दलम् एतत् केवलं मतप्राप्त्यर्थं जनान् विचारविरोधे विभाजयति, न तु देशस्य हिताय विकासाय वा इति। तेन इह उक्तं यत् गत 10 वर्षेषु एतद्दलीयैः केवलं विपक्षिदलीयाः जनाः एव विशेषतः प्रपीडिताः।
सार्क इत्येतस्य दक्षिणैशिया क्षेत्रीय सहयोग संघटनस्य महासचिवः मोहम्मद गुलाम सरवर इत्यसौ स्वकीय प्रथमाधिकारिक यात्राक्रमे नवदिल्लीं समागतः। तस्य यात्रा एषा दक्षिणैशिया क्षेत्रे परस्पर सहयोग संवर्धनस्य अवसरत्वेन दृश्यमाना अस्ति। तावदसौ दक्षिणैशिया क्षेत्रीय सहयोग संघटनस्य भविष्यविषये अपि स्ववक्तव्यं प्रकाशयिष्यति। ध्यातव्यमेतद् यत् गतवर्षे एव बांग्लादेशस्य प्रशासने कार्यरतः मोहम्मद गुलाम सरवर इत्यसौ दक्षिणैशिया क्षेत्रीय सहयोग संघटनस्य महासचिवपदे नियुक्तः अभवत्। तावत् एतस्मिन् महनीये पदे समासीनस्य तस्य एषा भारतस्य प्रथमा यात्रा अस्ति। केदारनाथ, गंगोत्री, यमुनोत्री इत्येतेषां धाम्नां कपाटोद्घाटनात् पश्चात् अद्य प्रभृति बद्रीनाथ धाम्नः अपि द्वारं समुद्घाटितम् अभवत्। बद्रीनाथमन्दिरं तावत् 15 क्विण्टल् परिमितैः पुष्पैः समलङ्कृतम् अस्ति। प्रभूतसंख्यायां भक्तानाम् आगमनं दृष्ट्वा प्रशासनपक्षतः सर्वाः सन्नद्धताः अपि साधिताः सन्ति। केदारनाथधाम्नः कपाटोद्घाटनानन्तरम् उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्यसौ उक्तवान् यत् पवित्रं दिनं साम्प्रतं सम्प्राप्तं। द्वाराणि उद्घाटितानि अथ बृहत् संख्यायां श्रद्धालवः आगच्छन्तः सन्ति इति नूनं तोषास्पदम्। प्रिय वीक्षकाः, अस्मदीयायां डीडी न्यूज़ वाहिन्याम् उपदश वर्षेभ्यः सन्ततं प्रसार्यमाणस्य संस्कृतसाप्ताहिकस्य वार्तावलीकार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणं यथापूर्वम् अद्य प्रातः 7:30 जायेत इति संस्कृतप्रियैः अवश्यं ध्यातव्यम्। कालतो रोहति बीजमुक्तम् श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। यतो हि यत् किंचित न ज्ञातमस्ति तत् सरलतरमपि काठिन्यं भजते, यत् किंचित ज्ञातं वर्तते तत् कठिनतरमपि सरलताम् आपनोति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।